ओम श्री गुरुभ्यो नमः। हरि ओम। अस्य भ्रातृव्यः भ्रातृव्यो भवति भवति गर्भः गर्भो वै वा एषः एष यत् यद्दीक्षितः दीक्षितो योनिः योनिर्दीक्षितविमितम् दीक्षितविमितं यत् दीक्षितविमितमिति दीक्षितविमितं यद्दीक्षितः दीक्षितो दीक्षितविमितात् दीक्षितविमितात् प्रवसेत् दीक्षितविमितादिति दीक्षिता विमितात् प्रवसेद्यथा प्रवसेदिति प्रवसेत् यथा योनेः योनेर्गर्भः गर्भः स्कन्दति स्कन्दति तादृगेव एव तत् तन्न न प्रवस्तव्यम् प्रवस्तव्यमात्मनः प्रवस्तव्यमिति प्रवस्तव्यम् आत्मनो गोपीठायैषः एष वै व्याघ्रः व्याघ्रः कुलगोपः कुलगोपो यत् कुलगोप इति कुलगोपः यदग्निः अग्निस्तस्मात् तस्माद्यत् यद्दीक्षितः दीक्षितः प्रवसेत् प्रवसेत्सः प्रवसेदिति प्रवसेत् स एनमीश्वरः ईश्वरो नोत्थाय अनोत्थाय अनोत्थायेत्यनो उत्थाय हन्तोर्न न प्रवस्तव्यम् प्रवस्तव्यमात्मनः प्रवस्तव्यमिति प्रवस्तव्यम् आत्मनो गुप्त्यै दक्षिणतः दक्षिणतः शय एतद्वै यजमानस्यायतनम् आयतनघ्स्वे आयतनमित्यायतनम् स्व एवायतने आयतने शये आयतन इत्यायतने शयेऽग्निम् अग्निमभ्यावृत्य शये अभ्यावृत्येत्यभिआवृत्य शये देवताः देवता एव यज्ञमभ्यावृत्य शये अभ्यावृत्येत्यभिआवृत्य शय इति शये पुरोहविषि देवयजने पुरोहविषीति पुरहविषि देवयजने याजयेत् देवयजन इति देवयजने याजयेद्यम् यं कामयेत कामयेतोप उपैनम् एनमुत्तरः
उत्तर इत्युत्तरः यज्ञो नमेदभि अभिसुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् जयेत् जयेदिति इत्येतद् एतद्वै वै पुरोहविः पुरोहविर्देवयजनम् पुरोहविरिति पुरः हविः देवयजनयस्य देवयजनमिति देवयजनम् यस्य होता होता प्रातरनुवाकम् प्रातरनुवाकमनुब्रुवन् प्रातरनुवाकमिति प्रातः अनुवाकम् अनुब्रुवन्नग्निम् अनुब्रुवन्नित्यनुब्रुवन् अग्निमपः अप आदित्यम् आदित्यमभि अभिविपश्यति विपश्यत्युप विपश्यतीति विपश्यति उपैणम् एनमुत्तरः उत्तरो यज्ञः उत्तर इत्युत्तरः यज्ञो नमति नमत्यभि अभिसुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् जयति जयत्याप्ते आप्ते देवयजने देवयजने याजयेत् देवयजन इति देवयजने याजयेत् भ्रातृव्यवन्तम् भ्रातृव्यवन्तम् पन्थाम् भ्रातृव्यवन्तमिति भ्रातृव्यवन्तम् पन्थाम् वाधिस्पर्शयेत् अधिस्पर्शयेत् कर्तम् अधिस्पर्शयेदित्यधिस्पर्शयेत् कर्तम् वा यावत् यावन्न नानसे अनसे यातवै न रथाय रथायैतत् एतद्वै वा आप्तम् देवयजनम् देवयजनमाप्नोति देवयजनमिति देवयजनम् आप्नोत्येव एव भ्रातृव्यम् नैनम् एनम् भ्रातृव्यः भ्रातृव्य आप्नोति आप्नोत्येकोन्नते एकोन्नते देवयजने एकोन्नत इत्येक उन्नते देवयजने याजयेत् देवयजन इति देवयजने याजयेत् पशुकामम् पशुकाममेकोन्नतात् पशुकाममिति पशुकामम् एकोन्नतात् वै एकोन्नतादित्येक उन्नतात् वै देवयजनात् देवयजनादङ्गिरसः देवयजनादिति देवयजनात् अङ्गिरसः स्वशून् पशून सृजन्त असृजन्तान्तरा अन्तरा सदोहविद्धाने सदोहविद्धाने उन्नतम् सदोहविद्धाने इति सदः हविद्धाने उन्नतज्ञः स्यात् उन्नतमित्युत्तमम् स्यादेतत् एतद्वै वा एकोन्नतम् एकोन्नतम् देवयजनम् एकोन्नतमित्येक उन्नतम् देवयजनम् पशुमान् देवयजनमिति देवयजनम् पशुमानेव पशुमानिति पशुमान् एव भवति भवतिर्युयन्नते
त्र्युन्नते देवयजने त्र्युन्नत इति त्रि उन्नते देवयजने याजयेत् देवयजन इति देवयजने याजयेत् सुवर्गकामम् सुवर्गकामम् त्र्युन्नतात् सुवर्गकाममिति सुवर्गकामम् त्र्युन्नताद्वै त्र्युन्नतादिति त्रि उन्नतात् वै देवयजनात् देवयजनादङ्गिरसः देवयजनादिति देवयजनात् अङ्गिरसः सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकमायन् आयन्नन्तरा अन्तराहवनीयम् आहवनीयम् च आहवनीयमित्याहवनीयम् च हविर्धानम् हविर्धानम् च हविर्धानमिति हविः धानम् चोन्नतम् उन्नतम् स्यात् उन्नतमित्युत नतम् स्यादन्तरा अन्तरा हविर्धानम् हविर्धानम् च हविर्धानमिति हविः धानम् च सदः सदश्च चान्तरा अन्तरा सदः सदश्च गारुहपत्यम् गारुहपत्यम् च गारुहपत्यमिति गारुहपत्यम् चैतत् एतद्वै वै त्र्यन्नतम् त्र्यन्नतम् देवयजनम् त्र्यन्नतमिति त्रि उन्नतम् देवयजनकम् सुवर्गम् देवयजनमिति देवयजनम् सुवर्गमेव सुवर्गमिति सुवर्गम् एव लोकम् लोकमेति प्रतिष्ठिते प्रतिष्ठिते देवयजने प्रतिष्ठित इति प्रतिष्ठिते देवयजने याजयेत् देवयजन इति देवयजने याजयेत् प्रतिष्ठाकामम् प्रतिष्ठाकाममेतत् प्रतिष्ठाकाममिति प्रतिष्ठाकामम् एतद्वै वै प्रतिष्ठितम् प्रतिष्ठितम् देवयजनम् प्रतिष्ठितमिति प्रतिष्ठितम् देवयजनम् यत् देवयजनमिति देवयजनम् यत् सर्वतः सर्वतः समम् समम् प्रति प्रत्येव एव तिष्ठति तिष्ठति यत्र यत्रान्यान्याः अन्या ओषधयः अन्या इत्यन्याः अन्याः ओषधयो व्यतिशक्ताः व्यतिशक्ताः स्युः व्यतिशक्ता इति वि अतिशक्ताः स्युस्तत् तद्याजयेत् याजयेत् पशुकामम् पशुकाममेतत् पशुकाममिति पशुकामम् एतद्वै वै पशूनाम् पशूनागम् रूपम् रूपगम् रूपेण रूपेणैव एवास्मै अस्मै पशून् पशूनव अवरुन्धे रुन्धे पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति निर्वृतिगृहीते निर्वृतिगृहीते देवयजने निर्वृतिगृहीत इति निर्वृतिगृहीते देवयजने याजयेत् देवयजन इति देवयजने याजयेद्यम् यम् कामयेत कामयेत निर्वृत्या निर्वृत्यास्य निर्वृत्येति निहृत्या अस्य यज्ञम् यज्ञम् ग्राहयेयम् ग्राहयेयमिति इत्येतत् एतद्वै वै निर्वृतिगृहीतम्
निरृतिगृहीतम् देवयजनम् निरृतिगृहीतमिति निरृतिगृहीतम् देवयजनं यत् देवयजनमिति देवयजनम् यत्सदृश्यैः सदृश्यै सत्याः सत्या वृक्षम् रक्षन् निरृत्या निरृत्यैव निरृत्येति निरृत्या एवास्य अस्य यज्ञम् यज्ञम् ग्राहयति व्यावृत्ते व्यावृत्ते देवयजने व्यावृत्त इति आवृत्ते देवयजने याजयेत् देवयजन इति देवयजने याजयेत् व्यावृत्कामम् व्यावृत्कामय्यम् व्यावृत्काममिति व्यावृत्कामम् यम् पात्रे पात्रे वा तल्पे तल्पे वा मीमागंसेरन् मीमागंसेरन् प्राचीनम् प्राचीनमाहवनीयात् आहवनीयात् प्रवणम् आहवनीयादित्याहवनीयात् प्रवणग्रस्यात् प्रवणमिति प्रावणम् स्यात् प्रतीचीनम् प्रतीचीनम् गार्हपत्यात् गार्हपत्यादेतत् गार्हपत्यादिति गार्हपत्यात् एतद्वै वै व्यावृत्तम् व्यावृत्तम् देवयजनम् व्यावृत्तमिति आवृत्तम् देवयजनम् देवयजनमिति देवयजनम् पाप्मना पाप्मना भ्रातृव्येण भ्रातृव्येण आवर्तते वर्तते नैनम् एनम् पात्रे पात्रेण तल्पे तल्पे मीमागुंसन्ते मीमागुंसन्ते कार्ये कार्ये देवयजने देवयजने याजयेत् देवयजन इति देवयजने याजयेत् भूतिकामम् भूतिकामम् कार्यः भूतिकाममिति भूतिकामम् कार्यो वै वै पुरुषः पुरुषो भवति भवत्येव एवेत्येव सेभ्य उत्तरवेदिः उत्तरवेदिः सिगुंहीः उत्तरवेदिरित्युत्तरवेदिः सिगुंही रूपम् रूपम् कृत्वा कृत्वोभयान् उभयानन्तरा अन्तरापक्रम्य अपक्रम्यातिष्ठत् अपक्रम्येत्यपाक्रम्य अतिष्ठत्ते ते देवाः देवामन्यन्त अमन्यन्त यतरान् वै वा इयम् इयमुपावर्त्स्यति उपावर्त्स्यति ते उपावर्त्स्यतीत्युपा आवर्त्स्यति त इदम् भविष्यन्ति भविष्यन्तीति इति उपामन्त्रयन्त अमन्त्रयन्त सा ब्रवीत् अब्रवीद्वरम् वरम् वृणै वृणै सर्वान् मया कामान् यज्ञवथ अश्नवथ पूर्वान्तो तुमाग्नेः अग्नेराहुतिः आहुतिरश्न्यवतै आहुतिरित्याहुतिः अश्न्यवता इति तस्मादुत्तरवेदिम् उत्तरवेदिमित्युत्तरवेदिम् पूर्वामग्नेः व्याघारयन्ति वारे वृतम् व्याघारयन्तीति आघारयन्ति वारे वृतगुंहि
वारे वृतमिति वारे वृतम् यस्यै अस्यै शम्यया परिमिमीते मिमीते मात्रैव अस्यै साथो अथ युक्तेन अथ इत्यथो युक्तेनैव एव युक्तमव अवरुन्धे रुन्धे वित्तायनी मे वित्तायनीति वित्तायनी नेसि असीति इत्याह आह वित्ताहि ह्येनानावत् आवत् तिक्तायनी मे तिक्तायनीति तिक्तायनी मेसि असीति इत्याह आह तिक्तान् हि ह्येनानावत् आवदवतात् अवतान्मा नाथितमिति इत्याह आह नाथितान् हि ह्येनानावत् आवदवतात् अवतान्मा व्यथितमिति इत्याह आह व्यथितान् हि ह्येनानावत् आवद्विधेरग्निः अग्निर्नभः नभो नामाग्ने अग्ने अंगिरः अंगिर इति त्रिर्हरति य एवैषु येषु लोकेष्वग्नयः तानेव अवरुन्धे तूष्णीम् चतुर्थकम् हरत्यनिरुक्तमेव अनिरुक्तमित्यनिः उक्तम् एवाव अवरुन्धे रुन्धे सिगुंहेरसि महिषीरसि असीति इत्याह आह सिगुंहेर्हि एषा रूपम् कृत्वा उभयानन्तरा अपक्रम्यातिष्ठत् अपक्रम्येत्यपक्रम्य अधिष्ठदुरु प्रथस्वोरु उरुते ते यज्ञपतिः प्रथताम् यज्ञपतिरिति यज्ञपतिः प्रथतामिति इत्याह आह यजमानमेव प्रजया पशुभिः प्रजयेति प्राजया पशुभिः प्रथयति पशुभिरिति पशुभिः प्रथयति ध्रुवासि असीति इति सगं हन्ति धृत्यै देवेभ्यः शुम्भस्व देवेभ्यः शुम्भस्वेति अवच चोक्षति उक्षति किरति शुद्ध्या इन्द्रघोषस्त्वा इन्द्रघोष इतीन्द्रघोषः वसुभिः पुरस्ताद् वसुभिः पुरस्तात् पातु इत्याह आह दिग्भ्यः एव दिग्भ्य इति दिग्भ्यः एनाम् प्रोक्षति उक्षति देवानिश्च चेत् उत्तरवेदिरुपावहन्ति उत्तरवेदिरित्युत्तरवेदिः
उपाववर्तीह उपाववर्तीत्युपा आववर्ति इहैव एव विजयामहे जयामः इति इत्यसुराः असुरा वज्रम् वज्रमुद्यत्य उद्यत्य देवान् उद्यत्येत्युदोद्यत्य देवानभि अभ्यायन्त आयन्त तानिन्द्रघोषः इन्द्रघोषो वसुभिः इन्द्रघोष इति इन्द्रघोषः वसुभिः पुरस्तात् वसुभिरिति वसुभिः पुरस्तादुप अपानुदत अनुदत मनोजवाः मनोजवाः पितृभिः मनोजवा इति मनः जवाः पितृभिर्दक्षिणतः पितृभिरिति पितृभिः दक्षिणतः प्रचेताः प्रचेता रुद्रैः प्रचेता इति प्राचेताः रुद्रैः पश्चात् विश्वकर्मा विश्वकर्मादित्यैः विश्वकर्मेति विश्वकर्मा आदित्यैरुत्तरतः उत्तरतो यत् उत्तरत इत्युत्तरतः यदेवम् एवमुत्तरवेदिम् उत्तरवेदिम् प्रोक्षति उत्तरवेदिमित्युत्तरवेदिम् प्रोक्षति दिग्भ्यः प्रोक्षतीति उक्षति दिग्भ्य एव दिग्भ्य इति दिग्भ्यः एव तद्यजमानः यजमानो भ्रातृव्यान् प्रणुदते नुदत इन्द्रः इन्द्रो यतीन् सालावृकेभ्यः प्रायच्छत् तान् दक्षिणतः उत्तरवेद्याः उत्तरवेद्या आगन् उत्तरवेद्या इत्युत्तरवेद्याः आदनयत् प्रोक्षणीनामुच्छिष्येत प्रोक्षणीनामिति उक्षणीनाम् उच्छिष्येत तच्छिष्येतेत्युदशिष्येत तद्दक्षिणतः दक्षिणत उत्तरवेद्यै उत्तरवेद्यैनि उत्तरवेद्या इत्युत्तरवेद्यै निनयेत् नयेद्यत् यदेव एव तत्र क्रूरम् तत्तेन शमयति यम् दृश्यात् तम् ध्यायेच्छुचैव अर्पयतीत्यर्पयति सोत्तरवेदिः उत्तरवेदिरब्रवीत् उत्तरवेदिरित्युत्तरवेदिः अब्रवीत् सर्वान् मया कामान् यश्नवत अश्नवथेति इति ते देवा अकामयन्तासुरान् भ्रातृव्यानभिभवेमेति इति ते जुहवुः अयोहवः सिगुंहीरसि असि सपत्नसाही स्वाहा सपत्नसाहीति सपत्नसाही स्वाहेति इति ते असुरान् भ्रातृव्यानभि अभ्यभवन् ते असुरान् भ्रातृव्यानभिभूय कामयन्त अभिभूयेत्यभिभूय अकामयन्त प्रजाम् विन्देमहि प्रजामिति प्रजाम् विन्देमहीति इति ते जुहवुः अजहव
अजुहवस्य गंहेः सिगंहेरसि असि सुप्रजावनिः सुप्रजावनिः स्वाहा सुप्रजावनिरिति सुप्रजावनिः स्वाहेति इति ते प्रजामविन्दन्त प्रजामिति प्राजाम् अविन्दन्त ते प्रजाम् वित्त्वा प्रजामिति प्राजाम् वित्त्वा कामयन्त अकामयन्त पशून् विन्देमहीति इति ते जुहवो अजुहवस्य गंहेः सिगंहेरसि असि रायस्पोषवनिः स्वाहा रायस्पोषवनिरिति रायस्पोषवनिः स्वाहेति इति ते पशून् विन्दन्त अविन्दन्त ते पशून् वित्त्वा कामयन्त अकामयन्त प्रतिष्ठाम् विन्देमहि प्रतिष्ठामिति प्रतिष्ठाम् विन्देमहीति इति ते जुहवः अजुहवस्य गंहेः सिगंहेरसि अस्यादित्यवनिः आदित्यवनिः स्वाहा आदित्यवनिरित्यादित्यवनिः स्वाहेति इति ते इमाम् प्रतिष्ठामविन्दन्त अविष्ठामिति प्रतिष्ठाम् अविन्दन्त ते इमाम् प्रतिष्ठाम् वित्त्वा प्रतिष्ठामिति प्रतिष्ठाम् वित्त्वा कामयन्त अकामयन्त देवताः आशिष उप आशिष इत्याशिषः उपेयाव यावेति ते जुहवः अजुहवस्य गंहेः सिगंहेरसि अस्या आवह वह देवान् देवयते यजमानाय देवयत इति देवायते यजमानाय स्वाहा स्वाहेति ते देवता आशिष उप आशिष इत्याशिषः आयन् पञ्च कृत्वा व्याघारयति पञ्चाक्षरा व्याघारयतीति आघारयति पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्च अक्षराः पङ्क्तिः पाङ्क्तः पाङ्क्तो यज्ञः यज्ञो यज्ञमेव एवाव अवरुन्धे रुन्धे अक्षया व्याघारयति तस्मात् व्याघारयतीति आघारयति तस्मादक्षया पशवोऽङ्गानि प्रहरन्ति हरन्ति प्रतिष्ठित्यै भूतेभ्यः प्रतिष्ठित्या इति प्रतिष्ठित्यै भूतेभ्यस्त्वा त्वेति इति स्रजम् उद्गृह्णाति ये य एव देवा भूतास्तेषाम् तद्भागधेयम् भागधेयमिति भागधेयम् तानेव तेन प्रीणाति पौदद्रवान् परिधीनिति परिधीन् परिदधाति येषाम् लोकानाम् विधृत्या अग्नेः विधृत्या इति विधृत्यै अग्नेस्त्रयः ज्यायागुंसः भ्रातर आसन्
आसन्ते ते देवेभ्यो हव्यम् वहन्तः प्रामीयन्त अमीयन्त सः सोऽग्निः अबिभेदित्थम् वावस्यः आर्तिमा अरिष्यतीति इति सः स निलायत सः स याम् वनस्पतिष्ववसत्ताम् ताम् पौतुद्रौ यामोषधीषु तागम् सुगन्धिते जने याम् सुगन्धिते जन इति सुगन्धिते जने याम् पशुषु ताम् पेत्वस्यान्तरा शृङ्गे इति शृङ्गे तम् देवताः प्रैषमिति एषम् ऐच्छन्तम् तमनु अविन्दन्तम् तमब्रुवन्नुपनः न आवर्तस्व हव्यम् नः नो वहेति इति सः सोऽब्रवीद्वरम् वृणै यदेव गृहीतस्याहुतस्य बहिः स्कन्दात् परिधीति परिधि स्कन्दात् तन्मे भ्रातॄणाम् भागधेयमिति भागाधेयम् असदिति इति यद्गृहीतस्याहुतस्य बहिः परिधि स्कन्दति बहिः परिधीति परिधि स्कन्दति तेषाम् तद्भागधेयम् भागधेयमिति भागाधेयम् तानेव तेन प्रीणाति सः अस्थन्वन्तो मे अस्थन्वन्त इत्यस्थन्वन्तः मे पूर्वे भ्रातरः अमेषतास्थानि शातया इति सः स यान्यस्थानि अस्थान्यशातयत अशातयत तत्पूतुद्रभवत् अभवद्यत् यन्मागुंसमुपमृतम् तत् उपमृतमित्युपमृतम् तद्गुल्गुलु यदेतान् सम्भारान् सम्भरतीति सम्भरत्यग्निम् सम्भरतीति सम्भरति अग्निमेव सम्भरति भरत्यग्नेः पुरीशमसीति इत्याह अग्नेर्हि एतत्पुरीशम् सम्भारा इति सम्भाराः अथो खलु अथो इत्यथो आहुरेते वावैनम् एनन्ते ते भ्रातरः परिशेरे यत्पौदुद्रवाः परिधयः
परिधय इति परिधयः इति बद्धमव अवस्यति स्यति वरुणपाशादेव वरुणपाशादिति वरुणपाशात् एवैने येने मुञ्चति येने इत्येने मुञ्चति प्रणेनेति नेनेति मेध्ये एव मेध्ये इति मेध्ये एवैने येने करोति येने इत्येने करोति सावित्र्यर्चा ऋचा हुत्वा हविर्धाने इति हविः धाने वर्तयति सवितृप्रसूत एव सवितृप्रसूत इति सवितृप्रसूतः एवैने येने इत्येने प्रवर्तयति वरुणः वरुणो वै वा एष दुर्वागुभयतः दुर्वागिति दुर्वाग् उभयतो बद्धो यदक्षः अक्षः स यदुत्सर्जेत् यजमानस्य उत्सर्जेदित्युत्सर्जेत् यजमानस्य गृहान् अभ्युत्सर्जेत् उत्सर्जेत् सुवाग्देव सुवागिति सुवाग् दुर्यागम् आवद वदेति इत्याह गृहा वै दुर्याः शान्त्यै पत्न्युपा कान्ताय कल्याणनिधये